सारे संसारे निजभजनदूरे जडधिया भ्रमन्तं मामन्धं परमकृपया पातुमुचितम्। मदन्यः को दीनस्तव कृपणरक्षाति निपुणः त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुशरणिः। उपेक्षा नो चेत् किं न हरसि भवध्यानविमुखां दुराशा भूयिष्ठां विधिलिपिमशक्तो यदि भवान्। शिरस्तद्वैधात्रं न खलु सुवृत्तं पशुपते कथं वां निर्यत्नं करनखमुखेनैव लुलितम्। विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरश्चतुष्कं संरक्ष्यं स खलु भुवि दैन्यं लिखितवान्। विचारः को वा मां विशद कृपया पाति शिवते कटाक्षव्यापारः स्वयमपि च दीनावनपरः। फलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलम्। कथं पश्येयं मा स्थगयति नमः सम्भ्रमजुषां निलिम्पानां श्रेणिर्निजकनकमाणिक्यमकुटैः। त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तस्त्यन्मूलां पुनरपि भजन्ते हरिमुखाः। कियाद्वा दाक्षिण्यं तव शिवमदाशा च कियती कदा वा मद्रक्षां वहसि करुणापूरितदृशा। दुरासा भूयिष्ठे दुरधिपगृहद्वारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके। मदायासन् किन्न व्यपनयसि कस्योपकृतये वदेयं प्रीतिश्चेत् तव शिवकृतार्था खलु वयम्।